ये विद्वांसः समुपस्थिताः भवन्ति ते अस्मिन् कार्यक्रमे विद्वांसः अपि वर्तन्ते, छात्राः अपि सन्ति, समवयस्काः अपि वर्तन्ते, अध्यापकाः अपि वर्तन्ते, समानरूपेण ते सर्वे सन्ति, तथा च सर्वे अध्यापकाः सम्भूय एकत्रीभूय पङ्क्त्याः समीचीनम् अर्थं कुर्युः, एतादृशी सङ्कल्पना कुलपति महोदयानां मनसि आसीत्। तदर्थम् एतादृशः कार्यक्रमः समारब्धः। पुनश्च विशिष्टव्याख्यानाय एकः अन्य अपि कार्यक्रमः विद्यते, शास्त्रीयव्याख्यानमालाकार्यक्रमः। अतः तस्य कार्यक्रमस्य तथा च अस्य कार्यक्रमस्य स्रष्टारः ब्रह्मारूपेण तथा च पालकाः विष्णुरूपेण अत्र मञ्चोपरि समुपस्थिताः विद्यन्ते कुलपतिपादाः। अस्य कार्यक्रमस्य साफल्यं सम्यक् प्रकारेण यथा भवेत् तथा अस्माभिः सर्वैः प्रयासः विधातव्यः। इदानीं प्रथमम् आरभ्यते व्याख्यानं। व्याख्यानं कीदृशं प्रेरणारूपं व्याख्यानं भवेत् तदर्थमेव विचिन्त्य सारस्वताचितरूपेण कृष्णप्रसादनिर्वाजीमहोदयं निवेदयामि। अत्रागत्य किमपि स्वकीयं व्याख्यानं योग्यं मार्गदर्शनरूपं व्याख्यानं ददति इति। सच्चिदानन्दरूपाय विश्वत्पत्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः। श्रीस्वामिनारायणः विजयते तरां। मञ्चोपस्थिता श्रीकुलपतय ज्ञानप्रकाशस्वामिनः, भक्तिमार्गेऽपि ज्ञानिनः ज्ञानप्रकाशस्वामिनः प्रविराजन्ते, गुणवन्तः ज्ञानवन्तः अपि निर्गुणदासमहाभागस्वामिनः अत्र विराजन्ते, आत्मप्रकाशस्वामिनः विराजन्ते, तान् सर्वान् अहं शिरसा प्रणम्य आत्मस्वव्याख्यानं प्रस्तौमि। शास्त्रपुनश्चर्या यद्यपि परम्परा अस्ति, गुरुकुलपरम्परा, शास्त्रपाठनं शास्त्ररक्षणम् एव, परन्तु वर्तमानसमयानुसारं केवलं परीक्षापद्धत्या एव पठनपाठनं भवति। यथा उक्तं पूर्ववक्त्रा, अतः पुनश्चर्याशास्त्रचिन्तनं भवेत्। अतः दिनत्रयमत्र शास्त्रचिन्तनं भविष्यति। अत्र व्याकरणविषये एव शास्त्रचिन्तनं भवेत्। तत्रापि अहं मन्ये महाभाष्यविषये एव, द्वितीय अन्येकविषये चर्चा भविष्यति। पदशः अक्षरशः चर्चा भविष्यति आवश्यकम्। योगेन चित्तस्य पदेन वाच्यं, मलं शरीरस्य च वैद्यकेन अपाकरोतं प्रवरं मुनीनां पातञ्जलिसन्ततमानतोऽस्मि। महाभाष्यस्य कर्ता श्री पतञ्जलिमुनिः वर्तते। स च योगेन चित्तस्य पदेन व्याकरणद्वारा वाग्नेश वाच्यस्य नाम
वाण्याः शरीरस्य वैद्यकेन च मलम् अपाकरोत् इति श्लोकेन च ज्ञायते अयम् एक एव पतञ्जलि चरकस्य कर्ता अनन्तरं वैद्यस्य योगस्य कर्ता योगशास्त्रस्य तो व्याकरणमहाभाष्यस्य भी कर्ता एक एव वर्तते इति पाणिनिमहावाक्यस्य महाभाष्यनिं निर्मातव्ये धृतावतार लोकयितैषि भगवान् पतञ्जलिः पाणिनि व्याकरणशास्त्रस्य सूत्राध्यायी इति नाम्ना प्रसिद्धग्रन्थः वर्तते तत्र अनेकैः विद्वद्भिः विविधानां ग्रन्थानां टीकानां च रचना कृता कात्यायनो महावैयाकरणः पाणिनेः सूत्रेषु उक्तानुक्तदुरुक्तादिदोषनिवारणार्थं वार्तिकानि विरचय्य व्याकरणस्य पूर्णताम् अनयत् ततः शेषावतारः पतञ्जलिः समवतीर्य महाभाष्यं कृतवान् भगवता पतञ्जलिना महाभाष्यस्य भाष्यं विरचय्य बहु उपकृतं व्याकरणस्य कृते भाष्यं नाम किम् इति उक्तं सूत्रार्थो वर्ण्यते यत्र वाक्यैः सूत्रानुसारिभिः स्वपदानि च वर्ण्यन्ते भाष्यं भाष्यविदो विदुः आक्षिप्यभाषणाच्च वा भाष्यम् इति यत् विस्मृतम् अदृष्टं वा सूत्रकारेण तत् स्फुटं वाक्याकारो ब्रवीत्येव तेनादिष्टं च भाष्यकृत् सूत्रकारेण पाणिनिना यत्र विस्मृतं तत्र वाक्यकारः कात्यायने पूर्णं कृतवान् इति वाक्यकारेण च न दृष्टं न च तथा स्पष्टीकृतं तत् भाष्यकारेण भाष्यं कृत्वा पूर्णता अनयति महाभाष्य भाष्यमाध्यमेन व्याकरणपठनपाठनस्य परम्परा उपस्थापिता इति मन्ये पाणिनेः व्याकरणस्य व्यवहारिकपक्षश्च उपस्थापितः पतञ्जलिना तच्च ज्ञायते विदुषः वैयाकरणस्य शकटचालकस्य संवादम् उपस्थाप्य तथा च सूत्रार्थं स्पष्टयितुं लौकिकानि उदाहरणानि च प्रदाय सिद्धं कृतं लोकतः अर्थकृते शास्त्रनियमः धर्मनियम इति वचने च पतञ्जलिना अतः भाष्यम् इति शब्देनैव ज्ञायते भाषा विषयकं व्याकरणं भाषामाध्यमेनैव व्याकरणपाठनपरम्परा माने तत्र लौकिकव्यवहारस्य माने व्यवहारस्य ज्ञानं च भाष्येन ज्ञातुं शक्यते ऐन्द्रचान्द्रप्रजाप्रात्यादि नवद्विधेषु व्याकरणेषु महेश्वरप्रसादात् पाणिनिमुनि प्रणीतं व्याकरणशास्त्रं मूर्धन्यं शाश्वत सारवच्च सर्वैः अङ्गीक्रियते उक्तं च पाणिनीयमहाशास्त्रं शब्दसाधुत्वलक्षणं सर्वोपकारकं ग्राह्यं कृष्णं त्यज्यं न किञ्चन व्याकरणं नाम अर्थविशेषम् आश्रित्य स्वरप्रकृति प्रत्ययादीन् पदस्वरादिविशेषज्ञापक विशेषण आसमन्तात् वैदिकान् लौकिकान् च शब्दान् प्रसिद्धान् करोति छन्दसां वेदानां च प्रथमं मुख्यं सारभूतं प्रधानं च अङ्गं व्याकरणमिति वदन्ति बुधाः व्याक्रियन्ते व्युत्पाद्यन्ते अनेन शब्दा इति व्युत्पत्त्या करणार्थ लुट् प्रत्ययान्तो अयं व्याकरणशब्दः शब्दानुशासनम् इति व्याकरणस्य अन्वर्थं नाम अन्वर्थं नाम अनुशिष्यते असाधुशब्देभ्यः विविच्य बोध्यन्ते इति अनुशासनं शब्दानाम् अनुशासनं शब्दानुशासनम् इति व्युत्पत्त्या करणार्थ लुट् प्रत्ययन्तो अयम् अपि अनुशासनशब्दः शब्दशास्त्रपदेन समानार्थीकरणात् शब्दानुशासनं नाम शास्त्रं तच्च व्याकरणम् एव अतः भगवता महाभाष्ये भाष्यकारेण पतञ्जलिना अथ शब्दानुशासनम् इति व्याकरणस्य साक्षात् प्रयोजनम् उक्तम् अथ शब्दस्य मङ्गलादीनाम् अनेकार्थत्वं नाम लिङ्गाद्यनुशासनेन अनुदिष्टं यथा च मङ्गलान्तरारम्भप्रश्नकाष्ठेषु अथो अथ इति अतः अथ शब्द अत्र अनेकार्थान् निराकृत्य आरम्भार्थे प्रयुक्तः अस्ति अथ शब्दानुशासनम् इत्यस्य अर्थः इतः परं शब्दानाम् अनुशासनम् आरभ्यते इति
अधिकारार्थे प्रयुक्त अधिकारस्य प्रयुक्तः अधिकारस्य अर्थो भवति प्रस्तुतीकरणम् आरम्भश्च शब्दानुशासनेन च प्राणिनि प्रणीतं व्याकरणं विवक्ष्यते। यदि केवलं अथ शब्दानुशासनम् इति स्थाने शब्दानुशासनम् इति एता उक्ता उक्तं चेत् सन्देहः स्यात् शब्दानुशासनं प्रस्तुतं वा न इति। अतः अथ शब्द प्रयुक्त तस्मात् व्याकरणशास्त्रस्य शब्दानुशासनं भवति साक्षात् प्रयोजनं। पारम्परेण तु वेदरक्षादिभिः अतः एव उक्तं रक्षोः लघुसन्देहः प्रयोजनम्। अनुषङ्गिकानि तु ते सुराः दुष्टशब्दः यदधीतं यस्तु प्रयुङ्क्ते अविद्वांसः विभक्तिं कुर्वन्ति यो वा इमान् चत्वारि शृङ्गा त्रयो अद्य पादाः अस्य पादाः इति उतत्त्वं शक्तोमिव सारस्वतीं दशम्यां पुत्रस्य सुदेवो शिवरुण इति। अनेन प्रकारेण सन्नो देवीरभिष्टये आपो भवन्तु पिते इत्यादि वैदिकशब्दानाम् उपकारिण लौकिकशब्दा गौ अश्व पुरुष हस्ति शकुनि इत्यादयः अनुशिष्यन्ते नाम व्युत्पत्त्या संस्क्रियन्ते अथवा प्रकृतिप्रत्ययविभागवत्तया बोध्यन्ते इति शब्दानुशासनम्। अनुशासनशब्दः अनुपूर्वकशासधातोः लुट् प्रत्यये सिद्ध्यते। लुट् इति कृत्यप्रत्ययः धातोभिहित अतिङ् प्रत्यये वर्तते। शब्दानाम् अनुशासनं शब्दानुशासनमिति षष्ठी तत्पुरुष समासः कर्मणि च इति सूत्रेण यत्र कर्मणि सति तत्र समासो निषिध्यते। शब्दानाम् अनुशासनमिति षष्ठी विभक्ति भवितुं नार्हति इति। अतः शब्दानुशासनमिति असाधुशब्दः स्यात् इति शङ्कायं यथा उच्यते उभयप्राप्तौ कर्मणि। अतः बहुव्रीयो उभयो प्राप्ति यस्मिन् कृत् प्रत्यये तत्र कर्मणि एव षष्ठी भवति न कर्तरि इति। बहुव्री ज्ञानबलात् नियम्यते यथा आश्चर्यो गवां दोहो अगोपेन अत्र कर्मण्येव षष्ठी वर्तते। शब्दानाम् अनुशासनं वर्तते न तु अर्थानाम् अनुशासनम्। अत्र उभयो प्राप्ते अभावात् कर्मणि एषा षष्ठी न भवति। अतः कर्तृकर्मणो कृति इति कृतयोगे कर्तरि कर्मणि च चैत्य उभयप्राप्तौ कर्मणि षष्ठी नास्ति अतः कर्मणि चैत्यनेन निषेधो न भवति। व्याकरणं विना वेदानाम् अर्थं ज्ञातुं न शक्यते तथा साधुशब्देनैव अर्थज्ञाने पुण्यं भवति न अपशब्देन अर्थज्ञाने। उक्तं च भगवता पतञ्जलिना भाष्यकारेण समानानाम् अर्थावगतौ शब्देन च अपशब्देन शास्त्रेण धर्मनियमे लोकतो अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियम च पुनश्च एकशब्दः सम्यक् ज्ञातः शास्त्रान्वितासु प्रयुक्त स्वर्गे लोके कामधु भवति। व्याकरणस्य आयुर्वेद एव मङ्गलानां चिकित्सक सर्वमहाविद्याधृत सर्वविद्या पवित्र सन् मोक्षार्थपदपुरुषार्थप्राप्ते एक ऋजुपन्था वर्तते। लोके च सर्वाधिका शब्दे निबद्ध अत एव सर्वेषां विद्यानां शक्तिग्रासन् व्याकरणं वेदज्ञानद्वारा मोक्षस्य द्वारं वर्तते। अतः पतञ्जलेः अर्थबोधकं शास्त्रं शब्द एव अतः शब्दानुशासनमिति व्याकरणस्य अन्वर्थम् अवर्तते। अतः शब्दसारल्योऽपि भगवता महाभाष्यं सरल अर्थे परन्तु भावः गम्भीरं वर्तते। भावगम्भीरं भावज्ञानार्थं रहस्यज्ञानार्थं किञ्चित् गुरुद्वारा अधीतव्यं भवति। तत्र एव भाव कथं भाष्यस्य आशयः वर्तते तथा अत्र चर्चा भविष्यति। अत्रैव मयापि प्रथमतः आरभ्य चतुर्थ अनेकपर्यन्तं भाष्यस्य रहस्यं भगवत्या वाग्देव्या कृपाप्रसादेन लिखितम् आसीत्। तत्र अवटङ्कनस्य मूल्यम् अपि तत्र विश्वविद्यालयेन कृतं प्रकाशनम् अवशिष्टं न जाने तत् पत्रं कुत्र पतितं यदि मिलति तस्य यदि प्रकाशनं भवेत् सर्वेषां छात्राणाम् अध्यापकानां हिताय भविष्यति इत्येव उक्त्वा विरमामि नमामि च। अस्तु तावत्। भूयांशो धन्यवादाः गुरुभ्यः।
श्रीमद्भि सम्यक प्रकारेण प्रतिपादितम् यत् शब्दानुशासनम् नामकः ग्रन्थः विद्यते, यत्र अनुशासन शब्दे ल्युट् प्रत्ययः विद्यते, करणे अर्थे अनुपसर्गः विद्यते, अनुशिष्यते अनेन इति अनुशासनम् शब्दानाम् अनुशासनम् इति शब्दानुशासनम्। इदानीं मम मनसि एकः प्रश्नः समुदेति, महाभाष्यं ग्रन्थः विद्यते अथवा शब्दानुशासनं ग्रन्थः विद्यते? कदाचित् शब्दानुशासनं नामकः ग्रन्थः विद्यते, महाभाष्यं तु विशेषणवाचकं पदम् अस्ति, तत्र भाष्यं भाषणयोग्यं, भाष्यं कीदृशम् अस्ति, महच्च तद् भाष्यम् इति महाभाष्यं, महाभाष्यं शब्दानुशासनम् अस्ति, अत्र किं विशेषवाचकं यत् पदं विद्यते शब्दानुशासनं, तत्तु इदानीं गौणम् अस्ति, तथा च विशेषणवाचकं पदं यत् महाभाष्यं विद्यते तद् विशेषरूपेण इदानीं प्रचलति। पुनश्च महाभाष्ये किं किम् उल्लिखितं विद्यते एतत् सर्वं संक्षिप्तरूपेण श्रीमद्भिः प्रस्तुतम्। इदानीम् अहं मुख्यातिथिरूपेण अत्र समुपस्थिताः सन्ति हिमाञ्जय जी पालिवाल, तान् अहं प्रार्थये स्वकीयं वक्तव्यं प्रस्तोतुम्। मञ्चस्थाः स्वामी पादाः एवम् अस्माकं सोमनाथ विश्वविद्यालयस्य कुलपति महाभागाः, संस्कृतभारत्याः अध्यक्षाः डाक्टर् कृष्णप्रसाद निरोला महोदयाः, एवं वाग्यदेव्याः सरस्वत्याः उपासकाः संरक्षकाश्च सर्वेभ्यो नमो नमः। अद्य व्याकरणशास्त्रपुनश्चर्या कार्यशालायाः अद्य उद्घाटनकार्यक्रमः। वस्तुतः अहं संस्कृतक्षेत्रस्य लघुकार्यकर्ता, यथा रामसेतुनिर्माणसमये चिक्रोडः आसीत् तथा संस्कृतक्षेत्रस्य अहम् एकः कार्यकर्ता। अतः गुजराते मम सर्वत्र प्रवासः चलति संस्कृतकार्यविषये, अतः केचन द्वित्राः विषयाः तत्सम्बद्धाः सन्ति इति कारणेन अहं भवतां पुरतः मम भावं प्रकटयामि। द्वित्रिवर्षेभ्यः पूर्वमेव भोपाले एकः लोकमन्थनकार्यक्रमः आसीत्, भारतभवन् इत्यादि विभिन्न